शुक्लांबरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। प्राणायामः ममोपात्ता समस्तदुरिता क्षयद्वारा श्रीपरमेश्वर प्रीत्यर्थं प्रोष्ठपद्यां हस्तर्क्ष्ये अध्यायोपाकर्म करिष्ये। गोमयेन भूमिमुपलिप्य दक्षिणतः प्राचीं रेखामुल्लिख्य तदारम्भादुदीचीं तदवसानात् प्राचीं तिस्रो मध्ये प्राचीरित्युल्लिख्य तदुल्लिखितं स्तण्डिलमभ्युक्ष्य अग्निमुपसमाधाय अग्निं दूतमिति मन्त्रेण अग्निं प्रतिष्ठाप्य अग्निं प्रज्वाल्य अग्निपरिसमूहनम् इमं स्तोममर्हते इति ऋचा पूर्वदक्षिणपश्चिमोत्तरस्थानेषु प्रकीर्णानग्नेः कणानेकीभावं प्रापय्य उपस्पृश्य धरामेध्वं कृणवामाह विंशिते चितयन्तः पर्वणा पर्वणा वयं जीवातवे प्रतरां साधया ध्योऽग्ने सख्ये मारिषामा वयं तव इति पूर्वकणान् परिसमूह्य उपस्पृश्य शकेमत्वां समिधं साधया धियस्त्वे देवा हविरदन्त्याहुतं
त्वमादित्यां आवहतान् युष्मस्यग्ने सख्ये मारिषामावयन्तव इति प्राग्वत् कृत्वा उपस्पृश्य इममित्यादि एतदन्तं परिसमोहनम् भूमिग्रहणाजपम् अग्नेः पश्चात् तृणादिभिः सहितौ भूमिगतावाङ्मुखौ हस्तौ कृत्वा इदं भूमेर्भजामहे इदं भद्रं सुमङ्गलम् परासपत्नान् बाधस्वान्येषाम् विन्दते धनम् इति जपेत् ब्रह्मोपवेशनम् अग्नेर्दक्षिणतः प्रागग्रैः षोडशदर्भैः ब्रह्मोपवेशनार्थम् आसनं प्रकल्प्य अस्मिन् कर्म होम कर्मणि ब्रह्माणं त्वां वृणे इत्येकं ब्राह्मणं वरयेत् ब्रह्मा वृतोऽस्मि करिष्यामि तेषु षोडशदर्भेषु एकं तृणं गृहीत्वा निरस्तः परावसुः इति तृणं नैऋत्यां दिशि निरस्य उपस्पृश्य आवसोः सदने सीदामि इति उदङ्मुखमुपविश्य ततः भूर्भुवस्सुवः बृहस्पतिर्ब्रह्माहं मानुषः ॐ इत्युच्चैर्जपेत् कलशपूजनं स्थण्डिलस्य ईशान्यदिग्भागे दृढं धबलम् उदकपूर्णकलशम् व्रीहिराशौ विन्यस्य सप्तऋषीन् सप्तभिः दर्भैः पञ्चाशता चतुरः कूर्चान्
चतुरो वेदान् स्थापयित्वा अस्मिन् कुम्भे सप्त ऋषीन् चतुरो वेदान् आवाहयामि आसनं समर्पयामि पादयोः पाद्यं समर्पयामि अर्घ्यं समर्पयामि आचमनीयं समर्पयामि पंचगव्यं समर्पयामि अभ्यञ्जनार्थमिदं तैलम् शरीरशोधनार्थमिदमपामार्गकल्कम् केशप्रक्षालनार्थमिदमामलककल्कम् यज्ञोपवीतं धारयित्वा शरीरलेपनार्थमिदं हरिद्राकल्कम् आपोहिष्ठेति स्नानं समर्पयामि स्नानानन्तरमाचमनीयं समर्पयामि वस्त्रार्थम् अक्षतान् समर्पयामि उपवीतार्थम् अक्षतान् समर्पयामि गन्धान् धारयामि गन्धस्योपरि अक्षतान् समर्पयामि नानाविध परिमल पत्रपुष्पाणि समर्पयामि धूपमाघ्रापयामि दीपं दर्शयामि भूर्भुवस्वः सत्यं तुर्तेन परिषिञ्चामि प्राणाय स्वाहा अपानाय स्वाहा व्यानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा आवाहिता देवताभ्यो नमः कदलीफलनैवेद्यं निवेदयामि निवेदनानन्तरम् आचमनीयं समर्पयामि पूगीफलसमायुक्तं नागवल्लीदलैर्युतं कर्पूरचूर्णसंयुक्तं ताम्बूलं प्रतिगृह्यताम्
ताम्बूलं समर्पयामि नीराजनं दर्शयामि मन्त्रपुष्पं समर्पयामि प्रदक्षिणनमस्कारान् समर्पयामि समस्तोपचारान् समर्पयामि कर्ता परिस्तरणं पूर्वदक्षिणोत्तरपश्चिमस्थानेषु प्रागुदगग्रान् त्रिवृतमास्तीर्य दर्भेष्वासीनः आज्यसंस्कार